प्रीतिं भक्तजनस्य यो जनयते विघ्नं विनिघ्नं स्मृतस् तं वृन्दारकवृन्दवन्दितपदं नत्वा मतङ्गाननं पाटिं सद्गणितस्य वच्मि चतुरप्रीतिप्रदां प्रस्फुटां संक्षिप्ताक्षरकोमलामलपदैर्लालित्यलीलावतीम्। यः आदौ गतः रविवासरः आसीत्। तस्मिन् वासरे समच्छेदविधानं मया पाठितं। सूत्रद्वयेन अहं पाठितवान्। एकः अन्योन्यहाराभिहतौ हरांशो राशो समच्छेदविधानमेवम् एकं सूत्रं। द्वितीयसूत्रं च वर्तते मिथो हराभ्याम पवर्तिताभ्यां यद्वा हरांशौ सुधियात्र गुण्यौ इति सूत्रद्वयं वर्तते। ह्यः इत्युक्ते आदिमः यः रविवासरः वर्तते तस्मिन् वासरे अहं यथा अपूर्णाङ्के द्वे यदा स्यातां तदा एव तेषां तयोः समच्छेदविधानं कथं करणीयम् इति अहं पाठितवान्। इदानीन्तनम् एतस्मिन् यद् वर्तते एतस्मिन् सूत्र नास्ति, एतद् उदाहरणं वर्तते। एतस्मिन् उदाहरणे एका पूर्णसंख्या वर्तते, द्वे संख्ये च अपूर्णे स्तः। अतः एतेषां समच्छेदः कथं करणीयं, समच्छेदं च कृत्वा तेषां संकलनमपि कथं करणीयं। संकलनम् इत्युक्ते तेषां संख्यानां योगः। योगः इत्युक्ते किं, बेरीज प्लस इति कथं करणीयम्। एतस्य कृते एतद् उदाहरणं वर्तते। अहं वदिष्यामि, सर्वैः पश्यन्तु। रूपत्रयं पञ्चलवस्त्रिभागो योगार्थमेतान् वदतुल्यहारान्। एते ग्रन्थकारिणः ये सन्ति भास्कराचार्याः, तेषां कन्यां प्रति वदति। तेषां कन्यां प्रति वदन्ति। किं वदन्ति ते महोदयाः? बाला लीलावती मह्यर्थं त्वं वद। रूपत्रयं पञ्चलवस्त्रिभागः एतेषां सर्वेषां योगार्थम्। एतेषां सर्वेषां योगार्थम्। एतेषां सर्वेषां तुल्यहारान् वद। बेटा, एतेषां सर्वेषां योगार्थं तुल्यहारान् वद। एतेषां सर्वेषां तुल्यहारान् वद। एतेषां सर्वेषां योगः भवद्भिः कर्तव्यम् इति तु तस्मिन् श्लोके न वर्तते, तर्हिपि सरलमस्ति। अतः अहम् अत्र तस्य उत्तरमपि लिखितवान्। परन्तु एतद्यत् श्लोकं वर्तते, एतस्मिन् श्लोके यत् पृष्टं पितृभिः बालिकां, तस्य उत्तरं तु केवलं यावदेव वर्तते। किं वर्तते तस्य उत्तरम्? एतदेव तस्य उत्तरम् अभूत् जातम्। एतदेव उत्तरम् अभूत्। एतस्य श्लोकस्य उत्तरं केवलं यावदेव अस्ति। सरलमस्ति। अतः अग्रे अहं पाठितवान् च तस्य उत्तरपर्यन्तमपि अहं गतवान्। रूपत्रयम् इत्युक्ते तिस्रः पूर्णा संख्या अपेक्षिता अत्र। तस्य छेदः रूपेण एकः तु अस्ति एव इति पाठशालायाम् अपि पाठयन्ति। अग्रिमा संख्या का वर्तते? पञ्चलवः इत्युक्ते एकपञ्चमांशः। अग्रे त्रिभागः, एतस्य कोऽर्थः भवति? एकतृतीयांशः। एतस्य अग्रे अहं लिखितवान् प्रश्नार्थकः चिह्नं, क्वश्चन मार्क्स अहम् अत्र लिखितवान्। एतस्य क अर्थः भवति? एतेषां सर्वेषां त्रयसंख्यानां समच्छेदविधानं तुल्यहारान् वद। कस्य कृते? योगार्थं। तस्य संकलनस्य कृते वद। संकलनम् अत्र भवद्भिः कर्तव्यम् इति प्रश्नं नास्ति। केवलं योगार्थं समच्छेदः करणीयः वा कृत्वा मां दर्शयतु इति एव। अतः अग्रे किम्? अत्र संख्यात्रयं वर्तते। अतः एकाकी एकदा एव त्रयाणां संख्यानां समच्छेदः भवितुं न शक्नोति।
संख्या कतिपि भवितुं शक्नुवन्ति तरीपि सर्वेषां संख्यानां समच्छेद एकस्मिन् समये कदापि न भवति। अतः तस्य कृते संख्याद्वयं गृहीत्वा समच्छेदः कृत्वा च द्वयसंख्यानां समच्छेदं संकलनं च कृत्वा यत् प्राप्यति तां संख्याम् एकां मत्वा अग्रिमा या संख्या वर्तते, अग्रिमा बहवः अपि भवितुं शक्नुवन्ति परन्तु एका एव ग्रहणीया। एका अग्रिमा गृहीत्वा एका च समच्छेदं संकलनं कृत्वा या आगतवती सा संख्या अग्रिमा एका च पुनः द्वयोः संख्ययोः समच्छेदं करणीयम्। अत्र संख्यात्रयः एव सन्ति, अतः अहं यद् उक्तवान् तावता एव एतद् भविष्यति। मन्यतां चतुर्था संख्या, पंचमा संख्या, षष्ठा संख्या, बहवः संख्या भवितुं शक्नुवन्ति परन्तु समच्छेदविधानं तु द्वयोः संख्ययोः एव भवति, न तु बहुसंख्यानां समच्छेदः एकदा भवति। बहुसंख्यानामपि समच्छेदः भवति, चु क्रमे क्रमेण सूत्रेण तत् करणीयं। द्वयोः संख्ययोः समच्छेदं कृत्वा अग्रिमा संख्या ग्रहणीया, द्वयोः संख्ययोः समच्छेदं कृत्वा अग्रिमा संख्या ग्रहणीया इति नियमेन भविष्यति। अस्तु, तर्हि अहं यद् उक्तवान् तेन नियमेन किं करणीयं? संख्याद्वयं ग्रहणीयं। प्रथमा संख्या रूपत्रयं, पूर्णा संख्यात्रयः वर्तते, तस्य छेदः एकः अधिकं पञ्चलव इत्युक्ते एक पंचमांश, एतेषां समच्छेदः कः? केवलं किं समच्छेदः भवति? समच्छेदस्य कृते अहं प्राक्तने रविवासरे अहं सूत्रं पाठितवान्। अन्योन्यहाराविहतौ हरांशौ राशौ समच्छेद विधानमेव। तेन सूत्रेण अत्र किं भविष्यति? त्रिभिः पंचगुणिते एकभिः पंचगुणिते च संकलस्य चिह्नं दातव्यम्। एकभिः एकगुणिते पंचभिः एकं गुणयित्वा च किम् आयास्यति? त्रिभिः पंचगुणिते सति पंचदश आयाति, एकभिः पंचगुणिते सति पंच आयाति, एकभिः एकगुणिते सति एक एव आयाति, पंचभिः एकगुणिते सति पंच आयाति। एतेषां संकलनं एतेषां गुणाकारः, एतेषां गुणाकारः, एतेषां सर्वेषां चतुर्णामपि गुणाकारं कृत्वा क आयास्यति? पंचदश छेद पंच, संकलनस्य चिह्नं अत्र दातव्यं, पुनश्च एक छेद पंच आयाति। समच्छेदः जातः, समच्छेद जाते सति किं करणीयं? द्वयोः मध्ये एकं छेदं संगृह्य गृहीत्वा यद् अंशरूपेण वर्तते तयोः संकलनं करणीयं। तयोः कयोः? संख्ययोः। तयोः संख्ययोः संकलनं करणीयम्। एका संख्या पंचदश वर्तते, एका च एक, एतयोः संख्ययोः संकलनं कुर्यात् च छेदरूपेण द्वयोः छेदयोः मध्ये एकस्य संग्रहणं करणीयम्। अतः पंच अहं गृहीतवान् च पंचदश एतस्मिन् एक संकलिते सति षोडश आयाति, छेदः पंच वर्तते। अतः संख्यात्रयोः मध्ये, संख्यासु त्रिषु मध्ये अत्र द्वयोः स्थाने एका संख्या आगतवती, अतः अवशिष्टा वर्तते अंतिमा संख्या। सा का वर्तते अंतिमा? एक तृतीयांश इति। अतः एका संख्या षोडश पंचमांशः च एक तृतीयांशः, अत्रापि तथैव प्रष्टव्यं। किम्? एतयोः संख्ययोः समच्छेदः कः? अथ अन्योन्यहाराविहतौ हरांशौ राशौ समच्छेद विधानमेव। एतेन एव सूत्रेण किं भविष्यति? षोडश, अत्र गुणाकारस्य चिह्नं दातव्यं। षोडशं त्रिभिः गुणितव्यं, यत् पञ्च वर्तते तं त्रिभिः गुणितव्यं। कस्मात् त्रिभिः एव? अग्रिमा या संख्या वर्तते तस्याः संख्यायाः छेदः तीसरा संख्या वर्तते, अतः यद् अग्रिमा संख्या वर्तते तस्य अंशरूपेण एकः, ताम् एकां संख्यां पञ्चभिः गुणयेत्। कस्मात्? या आदिमा संख्या वर्तते तस्याः संख्यायाः छेदः पञ्च अस्ति। अन्योन्यहाराः अभिहतौ, हराभ्यां हर्तव्यं नु,
हराभ्याम अन्योन्यम हर्तव्यम अतः एकं पंचभिः गुणयेत् अत्र हररूपेण त्रयः वर्तते एतां संख्यामपि पंचभिः गुणयेत् यतोहि आदिमाया संख्या वर्तते तस्याः संख्याच्छेदः पञ्च अस्ति तस्मात् अतः एतत् सर्वं कृत्वा षोडशं त्रिभिः गुणिते सति अष्टचत्वारिंशत् आयाति पंचम वा पंचभिः तीसरा संख्या गुणिते सति पंचदश आयाति पुनः एक गुणिते एक पंचभिः गुणिते सति पंच आयाति पंचभिः त्रिभिः गुणिते सति पंचदश आयाति अत्रापि समच्छेदः जातः नियमः कः अस्ति समच्छेदे जाते सति द्वयोः मध्ये एकस्य ग्रहणं कुर्यात् अतः एकस्य संग्रहणं कृत्वा च या यौ संख्यौ अंशरूपेण स्तः तयोः संख्ययोः मध्ये किं करणीयं संकलनम् अत्र अस्ति संकलनं करणीयमस्ति योगार्थं तस्मात् यदि व्यवकलनं स्यात् चेत् द्वयोः मध्ये व्यवकलनमपि भविष्यति अत्र संकलनं योगं करणीयमस्ति अतः अत्र किं करणीयं योगः करणीयम् अतः 48 अधिक 5 तस्य अंश छेदरूपेण 15 एतेषां संकलनं किं भविष्यति 53 तस्य छेदः 15 चेति अतः 3 अधिक 1/5 अधिक 1/3 एतयोः संख्ययोः समच्छेदं कृत्वा योगः अपि एतेषाम् अहं कृतवान् तो कृत्वा च आगतवान् 3/15 इति आगतम् अत्र तु यावती या संख्या आगतवती तत्र एव तस्य उत्तरं तु जातम् एतस्मिन् श्लोके यद् उक्तं तस्य तर्हि अपि अहम् अधिकम् उक्तवान् अत्र या अधस्तात् या संख्या वर्तते सा लघ्वी वर्तते या उपरिष्टात् संख्या वर्तते सा गुर्वी संख्या वर्तते अतः ज्ञायते इयं या संख्या वर्तते सा संख्या पूर्णा संख्या नास्ति तथैव अपूर्णा संख्या नास्ति इत्यपि प्रतीयते यतोहि उपरिष्टात् या संख्या वर्तते सा अधस्तात् या संख्या वर्तते तस्मात् संख्यातः सा संख्या गुर्वी वर्तते यदि उपरिष्टात् या संख्या वर्तते सा गुर्वी स्यात् चेत् पूर्णा संख्या अस्ति इति प्रतीयते तत् कथं प्रतीयते अहम् अग्रे वदिष्यामि यदि उक्तवान् चेत् कथं भविष्यति रे 15 3/50 भक्ते सति कः आयाति उत्तरं त्रयः च अत्र किम् आयास्यति 5 अधिक 3 इत्युक्ते कः आयास्यति 8 अध 15 एव 3.8 इयं संख्या वर्तते ज्ञातं सर्वैः अस्तु जय श्रीराम।